नमस्कारः प्रतिदिनं श्रूयता मूलं कार्यक्रमं प्रति भवतां सर्वेषां स्वागतम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं, संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरं। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम, विश्वं शान्ति समन्वितम्। प्रथमवारं वयं ध्वनिमुद्रणं शृणुमः, केवलं शृणुमः, द्वितीयतृतीयवारं च वयम् अनुवदामः। अद्य वयं प्रथमकाण्डस्य अन्तिमवर्गः, दशमवर्गः अस्ति, वारिवर्गः इति, तस्य प्रारम्भं कुर्मः। वयं मङ्गलाचरणेन आरम्भं कुर्मः। यस्य ज्ञानदया सिन्धु अगाधस्यानघा गुणाः, सेव्यतामक्षयो धीराः, सश्रिये चामृताय च। अद्य वयं केवलं प्रथमपञ्चश्लोकान् पश्यामः। प्रथमश्लोकः। अथ वारिवर्गः समुद्रोऽग्निरकूपारः, पारावारस्तरित्पतिः, उदन्वानुदधिः सिन्धुः, सरस्वान् सागरोर्नवः। अस्य श्लोक पदानि पश्यामः। समुद्रः इति अकारान्तः पुल्लिङ्गः समुद्रशब्दः, अब्धि इकारान्तः पुल्लिङ्गः अब्धिशब्दः, अकूपारः अकारान्तपुल्लिङ्ग अकूपारशब्दः, पारावारः अकारान्तपुल्लिङ्ग पारावारशब्दः, सरित्पतिः इकारान्तः पुल्लिङ्ग सरित्पतिशब्दः, उदन्वान् तकारान्तः पुल्लिङ्ग उदन्वत् शब्दः, उददिः इकारान्तः पुल्लिङ्गः उददिः शब्दः, सिन्धुः उकारान्तः पुल्लिङ्गः सिन्धुशब्दः, सरस्वान् तकारान्तः पुल्लिङ्गः सरस्वत् शब्दः, सागरः अकारान्तः पुल्लिङ्ग सागरशब्दः, अर्णवः अकारान्तः पुल्लिङ्ग अर्णवशब्दः। एतेषां सर्वेषाम् अर्थः वर्तते समुद्रः इति। अधुना प्रतिपदस्य पदोत्पत्तिः किञ्चित् पश्यामः, येन अस्माकं मनसि पदानां मानचित्रमपि भवति, तर्हि सम्यक् अस्माकं स्मरणे तिष्ठति। अत्र पश्यन्तु, समुद्रः इति अस्ति। आपः सम्यक् उदन्ति, क्लद्यन्ति इत्युक्ते आर्द्रीकरोति इति समुद्रशब्दः ततः आगच्छति। सम् उपसर्गपूर्वः पूर्वक उन्दधातोः रक् इति प्रत्ययं योजयित्वा। अब्धिः इति पदम्, अब्धिपदं तु आपः इत्युक्ते जलानि दीयन्ते, अत्र वर्तन्ते, अत्र वयं प्राप्नुमः इति कृत्वा अप् इति प्रातिपदिकम् अस्ति, ततः धातुं योजयित्वा वयम् अब्धिपदं प्राप्नुमः। अकूपारः न अ इति नञ्समासः वर्तते। न कुम् इत्युक्ते पृथ्वीं, पिपर्ति इत्युक्ते पूरयति इति अकूपारशब्दः। पारावारः तटद्वयम् अस्य वर्तते, पारम् अवारम् इति तटद्वयम् अस्य अस्ति इति पारावारशब्दः। सरित्पतिः सरितां पतिः इति समस्तपदमस्ति, सरित् पतिः पति इति। उदन्वान् उदकानि सन्ति अत्र, अत्र मतु प्रत्ययं योजयित्वा उदन्वत् शब्दं प्राप्नुमः। उदधिः उदकानि, उदानि इत्युक्ते उदकानि एव, वा दीयन्ते इति उदधि शब्दः। सिन्धुः स्यन्दते, स्यन्दनम् इति वयं जानीमः खलु, रथः इति, अत्र समान तत्र तेन क्रियापद तस्मात् क्रियापदात् एव धातुतः एव स्यन्दते इत्युक्ते श्रवति इति भिन्नर्थः अस्ति। श्रवति अनेन इति
उनादि प्रतिनियोजयित्वा सिंधु इति प्राप्नुमः। सरस्वान् सरः अस्य अस्ति इति कृत्वा श्रवति इति कृत्वा सरः अस्य अस्ति इति कृत्वा सरस् इति प्रातिपदिकात् मतुप् योजयित्वा सरस्वत् शब्दं प्राप्नुमः। सागरः सगरः इति राजा आसीत् खलु, सगरस्य राज्ञः अयम् अस्ति इति अयमस्ति इति कृत्वा सागरः इति पदं प्राप्नुमः। अर्णवः अर्णान्त् इत्युक्ते अर्णस् इति जलम् इति एव अर्थः अस्ति, अर्णान्त् इत्युक्ते जलानि अत्र सन्ति इति अर्णवशब्दः। तर्हि श्लोकं पुनः एकवारं पश्यामः, द्विवारं पश्यामः। असरित् इत्युक्ते नदी इति अर्थः, नदी सर्वे नद्यः तु सर्वाः नद्यः समुद्रे एव सम्मिलन्ति खलु इत्यतः। तर्हि पुनः द्विवारं वयं शृणुमः, अनुवदामः च। अथ वारिवर्गः समुद्रोऽभिरकूपारः पारावारः सरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्नवः। अथ वारिवर्गः समुद्रोऽभिरकूपारः पारावारः सरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्नवः। रत्नाकरो जलनिधिः यादः पतिरपां पतिः तस्य प्रभेदाः क्षीरोदः लवणोदस्तथा परे। तर्हि द्वितीयश्लोकस्य पदानि रत्नाकरः अकारान्तः पुल्लिङ्गः रत्नाकरशब्दः, जलनिधिः इकारान्तः पुल्लिङ्गः जलनिधिशब्दः, यादपतिः इकारान्तः पुल्लिङ्गः यादपतिः शब्दः, अपाम्पतिः इकारान्तः पुल्लिङ्गः अपाम्पतिशब्दः, क्षीरोदः अकारान्तः पुल्लिङ्गः क्षीरोदशब्दः, लवणोदः अकारान्तः पुल्लिङ्गः लवणोदशब्दः। अत्र प्रथमचत्वारि चतुर्णां तु अर्थः समुद्रः इति, अन्तिमद्वयं तु समुद्रविशेषः इति। तस्मिन् विषये इतोपि किञ्चित् वदामि अग्रे, अत्र पदोत्पत्तिं पश्यामः वयं। रत्नाकरः रत्नानाम् आकरः इत्युक्ते उत्पत्तिस्थानम् अयमस्ति इति रत्नाकरः इति पदम्। जलनिधिः जलानि निधीयन्ते अस्मिन् इत्युक्ते जलम् अत्र अस्ति यतः वयं प्राप्नुमः इति जलनिधिः। यादपतिः यादसां यादस् इत्युक्ते जलजन्तवः सन्ति खलु, मीनाः अन्ये अपि जलजन्तवः सन्ति, तर्हि तेषां तु नाम यादस् इति वर्तते। तर्हि यादसां जलजन्तूनां पतिः इति यादपतिः इति। अपाम्पतिः अपाम्पतिः इति एव अत्र समस्तपदमस्ति, अत्र तु अलुक्समासः वर्तते, विभक्तिः पूर्वपदस्य विभक्तेः लोपः न जायते। क्षीरो इति समुद्रस्य पदानि, समानार्थकपदानि, अन्ते तु समुद्रविशेष पदद्वयं वर्तते। क्षीरोदः इति अस्ति, क्षीरम् उदकं यस्य इत्यपि प्राप्तुं शक्नुमः विग्रहवाक्यं, नो चेत् क्षीरमिव स्वादु उदकं यस्य अस्ति इत्यपि प्राप्तुं शक्नुमः क्षीरोदः इति। लवणोदः लवणम् उदकं यस्य सः इति लवणं, सामान्यतया समुद्रस्य तु लवणम् उदकमेव भवति खलु, तर्हि लवणोदः भवति तथा। पुनः द्विवारं शृणुमः अत्र, कृपया अनुवदन्तु। रत्नाकरो जलनिधिः यादः पतिरपां पतिः तस्य प्रभेदाः क्षीरोदः लवणोदस्तथा परे। रत्नाकरो जलनिधिः यादः पतिरपां पतिः तस्य प्रभेदाः क्षीरोदः
लवणोदस्तथा परे। तृतीय श्लोक है। आपस्त्रीभोम निवार्वारी सलिलम कमलम जलम पयक्कीलालममृतम जीवनम भुवनम वनम। अस्य पदानि वर्तन्ते। आपः इति अस्ति प्रथमं, मूलशब्दः तु अप् इति एव प्रातिपदिकम् अस्ति, नित्यबहुवचनपदम् अस्ति, स्त्रीलिङ्गनित्यबहुवचनपदं, तर्हि पकारान्तः स्त्रीलिङ्गनित्यबहुवचनपदम् अस्ति अप् इति प्रातिपदिकं। वाः इति अत्र तु रेफान्त रकारान्तः रेफान्तः नपुंसकलिङ्गशब्दः वार् इति शब्दः अस्ति। वारि इकारान्तः नपुंसकलिङ्ग लिङ्गः वारिशब्दः। सलिलम् अकारान्तः नपुंसकलिङ्गः सलिलशब्दः। कमलम् अकारान्तः नपुंसकलिङ्गः कमलशब्दः। जलम् अकारान्तः नपुंसकलिङ्गः जलं शब्दः जलशब्दः क्षम्यताम्। पयः सकारान्तः नपुंसकलिङ्गः पयशब्दः। कीलालम् अकारान्तः नपुंसकलिङ्गः कीलालशब्दः। अमृतम् अकारान्तः नपुंसकलिङ्गः अमृतशब्दः। जीवनम् अकारान्तः नपुंसकलिङ्गः जीवनशब्दः। भुवनम् अकारान्तः नपुंसकलिङ्गः भुवनशब्दः। वनम् अकारान्त नपुंसकलिङ्गः वनशब्दः। एतेषां सर्वेषाम् अर्थः जलम् इत्येव अस्ति। पदोत्पत्तिमपि पश्यामः, शीघ्रं पश्यामः। प्रथमः तु आपः इति अस्ति, आप्नोति व्याप्नोति इति अत्र आप् धातुतः गै योजयित्वा आप् अप् इति प्रातिपदिकं प्राप्नुमः, तस्य नित्यबहुवचनपदमस्ति इति कृत्वा आपः इति भवति। वाः इति अस्ति, अत्र तु वारयति आवृणोति इति तत्र वारयति इति निवारयति इत्यपि अर्थः अस्ति, अन्य अर्थः अपि अस्ति, आवृणोति इत्यपि अस्ति। तर्हि आवृणोति इत्यस्मिन् अर्थे वृञ्धातुः अस्ति, तथा वार् इति प्राप्नुमः वयं। वार् इति रेफान्तपरमस्ति। वारि इति पुनः वारयति इति एव अस्ति, आवृणोति इति अत्र तु तृतीये तु तृषां वारयति निवारयति इति अर्थे अस्ति, द्वितीये तु आवृणोति इति अस्ति इत्यर्थे वारयति, अत्र तु निवारयति तृषां निवारयति इति कृत्वा वारिशब्दः अस्ति। सलिलं सलति इत्युक्ते गच्छति इति सलिलशब्दः। कमलं कम्यते वाञ्छते, यदा वृष्ट्यादिः भवति आदयः भवन्ति तर्हि अस्माकं मनः कम्यते वाञ्छते इति कृत्वा कलच् प्रत्ययं योजयित्वा कम् धातुतः कलच् प्रत्ययं योजयित्वा कमल इति शब्दः। जलं जलति इत्युक्ते आवृणोति इति अर्थः जलशब्दः। पयः पीयते इति कृत्वा पयशब्दः। कीलालं कीलम् इत्युक्ते वह्निज्वालाम् अस्ति खलु, वह्निज्वालां यत् अग्निः अस्ति खलु, तद् अलति वारयति निवारयति इति कीलालशब्दः। अमृतम् अस्मिन् मरणं नास्ति, अस्माकं जीवनपोषणाय बहु अत्युत्तमम् अस्ति खलु, आवश्यकरम् अस्ति खलु इति कृत्वा अमृतशब्दः। जीवनं जीव्यते अनेन भूतानि इति कृत्वा जीवनशब्दः। भुवनं भवन्ति इत्युक्ते उत्पद्यन्ते अस्मिन् भूतानि इति कृत्वा भुवनशब्दः। वनं वन्यते सेव्यते, वयं पिबामः खलु इति कृत्वा सेव्यते इति कृत्वा वनशब्दः। द्विवारं शृणुमः। आपस्त्रीभोम् निवार्वारि सलिलम् कमलम् जलम् पयःकीलालममृतम् जीवनम् भुवनम् वनम्। आपस्त्रीभोम् निवार्वारि सलिलम् कमलम् जलम् पयःकीलालममृतम् जीवनम् भुवनम् वनम्। अस्तु चतुर्थम् अपि पश्यामः। कबन्धमुदकम् पाथः पुष्करम् सर्वतो मुखम् अम्भोर्नस्तो यपानीय नीरक्षीराम्बुशम् वरम्। पदानि कबन्धम् अकारान्तः नपुंसकलिङ्गः कबन्धशब्दः। उदकम् अकारान्तः नपुंसकलिङ्गः उदकशब्दः। पाथम्
अकारान्तः नपुंसकलिङ्गः पाथशब्दः पुष्करम् अकारान्तः नपुंसकलिङ्गः पुष्करशब्दः सर्वतोमुखं मुखम् अकारान्तः नपुंसकलिङ्गः सर्वतोमुखशब्दः अम्बः सकारान्तः नपुंसकलिङ्गः अम्बशब्दः अर्णः सकारान्तः नपुंसकलिङ्गः अर्णशब्दः तोयम् अकारान्तः नपुंसकलिङ्गः तोयशब्दः पानीयम् अकारान्तः नपुंसकलिङ्गः पानीयशब्दः नीरम् अकारान्तः नपुंसकलिङ्गः नीरशब्दः क्षीरम् अकारान्तः नपुंसकलिङ्गः क्षीरशब्दः अम्बु उकारान्तः नपुंसकलिङ्गः अम्बुशब्दः शम्बरम् अकारान्तः नपुंसकलिङ्गः शम्बरशब्दः एतस्य तु पदोत्पत्तिः एवं वर्तते कबन्धम् इति अस्ति कम् इत्युक्ते सुखं बध्नाति मनुष्येषु बध्नाति जनेषु बध्नाति इति कबन्धपदम् उदकम् उनति इत्युक्ते क्लिद्यति इत्युक्ते अर्द्रीकरोति इति उदकशब्दः पाथम् ईयते इति पृट् प्रत्ययं योजयित्वा पाथशब्दः पुष्करं पुष्णाति पोषयति अस्माकं किं जन्तून् पोषयति इति कृत्वा पुष्करशब्दः सर्वतोमुखं सर्वतः अस्य मुखानि वर्तन्ते इति सर्वदिक्कपि गच्छति खलु जलम् इति कृत्वा सर्वतः मुखं सर्वतोमुख इति भवति अम्बः आप्नोति व्याप्नोति इति आप्धातुतः एव असुन् इति प्रत्ययं योजयित्वा अम्बस् शब्दः अर्णः रुच्यति इत्युक्ते गच्छति इति पुनः असुन् योजयित्वा अर्णस् शब्दः तोयं तायते पालयति इति अर्थः तायते इत्युक्ते इति कृत्वा तोयशब्दः पानीयं पीयते इति अनियर् प्रत्ययं योजयित्वा पानीयम् इति भवति नीरं नी धातुतः अत्र नी धातुः तु नयति प्रापयति खलु अस्मात् एकस्मात् स्थानात् अन्यस्मिन् स्थानं अन्यं स्थानं प्रापयति स्थानान्तरं प्रापयति यथा वयं नौका स्वीकृत्य गच्छामः चेत् तादृशं नयति इति कृत्वा नीरशब्दः क्षीरं घस्यते अद्यते इत्युक्ते वयं पिबामः इति कृत्वा क्षीरं घस् धातोः अत्र क्षीति आदेशः भवति मन्ये क्षीरम् इति भवति अम्बु अम्बते इत्युक्ते शब्दं करोति जलं तु शब्दं करोति खलु इति कृत्वा अम्बुशब्दः शम्बरं शम्बयति इत्युक्ते योजयति बध्नाति इति अर्थः योजयति इति शम्बरशब्दः द्विवारं शृणुमः कबन्धमुदकं पाथः पुष्करं सर्वतोमुखम् अम्भोर्नस्तो यपानीय नीरक्षीराम्बुशम्बरम् कबन्धमुदकं पाथः पुष्करं सर्वतोमुखम् अम्भोर्नस्तो यपानीय नीरक्षीराम्बुशम्बरम् मेघपुष्पं घनरसः त्रिषु द्वे आप्यमं मयं भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषो पदानि मेघपुष्पम् अकारान्तः नपुंसकलिङ्गः मेघपुष्पशब्दः घनरसः अकारान्तः पुल्लिङ्गः घनरसशब्दः आप्यम् अकारान्तः किमस्ति त्रिलिङ्गकः नो चेत् विशेषणरूपेण आयाति आप्यशब्दः अम्मयम् अकारान्तः त्रिलिङ्गकः विशेषणरूपेण सामान्यतया प्रयुक्तं भवति अम्मयशब्दः भङ्गः अकारान्तः पुल्लिङ्गः भङ्गशब्दः तरङ्गः अकारान्तः पुल्लिङ्गः तरङ्गशब्दः ऊर्मि इकारान्तः पुल्लिङ्गः अपि अस्ति स्त्रीलिङ्गः अपि अस्ति ऊर्मिशब्दः वीचिः इकारान्तः पुल्लिङ्गः वा स्त्रीलिङ्गः वा वीचिशब्दः अस्य पदोत्पत्तिः एवं मेघपुष्पं मेघस्य पुष्पमिव वर्तते जलम् इति कृत्वा
यदा यथा वृष्टिः भवति तदा तदा तु मेघपुष्पम् इति तस्य नाम। घनरसः, घनस्य इत्युक्ते मेघस्य रसः वर्तते इति कृत्वा अत्र मेघरसः घनरसः इति नाम। इति प्रथमद्वयं जलस्य समानार्थकपदम्। अनन्तरं तृतीयं चतुर्थं तु जलविकारः अस्ति, इत्युक्ते अपां विकारः इति शेङ् प्रत्ययं योजयित्वा आप्य इति प्राप्नुमः। अपां विकारः इत्यस्मिन् अर्थे अपि मयट् इति प्रत्ययं योजयित्वा अम्मय इति फलपदं प्राप्नुमः। सामान्यतया यत् यत्र फ्रात् भवति खलु, तत्र जलमस्ति चेत् कदाचित् फ्रात् भवति, तस्यापि एतादृशनाम आप्य अम्मय इति भवितुमर्हति। नो चेत् शर्बत् इति पिबामः खलु, रसं पिबामः खलु, तस्यापि नामकरणं तादृशं भवति, अम्मय नो चेत् आप्य इति नाम। भङ्गः, भज्यते छिद्यते इति, यदा तटे तस्य मेलनं भवति तरङ्गस्य, तदा तु तरङ्गजलस्य किं भवति, तत्र तु ते विनत्ति खलु, इति कृत्वा तरङ्गः इति, भङ्गः इति तस्य नाम भञ्जधातुतः। तरङ्गः, तरति प्लवते इति तरङ्गः। ऊर्मिः, ऋच्छति इत्युक्ते गच्छति इति अर्थे, ऋच्छति इति ऊर्मिः, ऊर्मि इति शब्दः। वीचि, वीचिः, भयति इत्युक्ते वर्धयति इति अर्थः, भयति इत्युक्ते वर्धयति, कुत्र वर्धयति, तटे जलं वर्धयति खलु सामान्यतया, यदा तरङ्गः भवति तस्य इति कृत्वा तरङ्गः इति अर्थः। तर्हि तरङ्गः इत्यस्य कृते भङ्गः, तरङ्गः, ऊर्मिः, वीचिः इति समानार्थकपदानि चत्वारि सन्ति। द्विवारं शृणुमः। मेघपुष्पं घनरसः त्रिषु द्वे आप्यमम्मयम् भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषो। मेघपुष्पं घनरसः त्रिषु द्वे आप्यमम्मयम् भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषो। एवम् अस्माकं पाठः अद्य समाप्तः, किन्तु इतोपि प्रायः निमिषत्रयं वर्तते इति कृत्वा पुनः एकवारं वयम् आरम्भतः शृणुमः वयम्। अत्र प्रश्नः अस्ति राघवमहोदयस्य, अन्येपि जनाः एवं कुर्वन्ति वा, पदपरिचयं कारयन्ति वा इत्युक्ते आम्, सर्वेपि सर्वेषु वर्गेषु पदपरिचयः भवति एव, किन्तु अत्र पदोत्पत्तिः वा श्लोकस्य उच्चारणं वा, यत्र उदाहरणत्वेन यत्र श्लोके प्रयोगः भवन्ति, तत्तु प्रत्येकस्य इच्छामनुसृत्य तत्र वर्गे वयं चर्चयामः, तावदेव अस्ति। अथ वारिवर्गः समुद्रो निरकूपारः पारावारस्सरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्नवः रत्नाकरो जलनिधिः यादःपतिरपां पतिः तस्य प्रभेदाः क्षीरोदः लवणोदस्तथा परे आपस्त्रीभोम् निवार्वारि सलिलम् कमलम् जलम् पयः कीलालममृतम् जीवनम् भुवनम् वनम् कबन्धमुदकम् पाथः पुष्करम् सत्वतोमुखम् अम्भोर्नस्तोयपानीयनीरक्षीराम्बुषम् वरम्। मेघपुष्पम् घनरसः त्रिषु द्वे आप्यमम्मयम् भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषो। तर्हि
एवं अद्यतनवर्गः समाप्तः वयं पञ्च श्लोकान् अत्र प्रथमकाण्डस्य अन्तिमवर्गः अस्ति वारिवर्गः इति अस्य वयं पञ्च प्रथम पञ्च श्लोकान् वयम् अत्र वयं समापितवन्तः अग्रे तु भविष्यति श्वः भविष्यति तर्हि अत्र विरमामः शान्तिमन्त्रम् अत्र सूचनाः अपि वर्तन्ते प्रथमम् अस्ति अस्माकम् अमृताभियानस्य अङ्गत्वेन देशभक्तिगीतानां वर्गः प्रचलति प्रतिमासं नूतनं गीतनं वयं पाठयामः तर्हि सर्वेषामपि अत्र उपस्थितिः भवतु अत्र tinyurl.com देशगीता इति जल जूम् ऐ डि अस्ति तत्र नो चेत् prouda@sbduac.ac गच्छन्ति चेत् विवरणानि प्राप्तुं शक्यन्ते अनन्तरम् अग्रिम February 20 विंशतितमे दिनाङ्के अत्र मातृभाषादिनं विश्वमातृभाषादिनं वर्तते तर्हि श्री चमो कृष्णशास्त्री महोदयस्य भाषणं भवति कृपया सर्वे अस्माकं यूट्यूब् गत्वा संस्कृतभारती USA यूट्यूब् गत्वा कृपया शृण्वन्तु इति मङ्गलश्लोकेन वयं विरमामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्ति